अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ आदौ प्रमुखवार्ताः। संयुक्त राज्य अमेरिकीय वायुसेनया ईरान देशस्य न्यूक्लियर साइट्स फोर्डो, नन्ताज़, एस्फहान इत्येतेषु कृतम् आक्रमणं राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ ट्रुथ इति जनसञ्चारपटले सूचनां प्रकाशितवान्। सिन्धु इत्याख्यस्य अभियानस्य अन्तर्गतम् ईरानतः भारतीयानां प्रत्यानयनक्रमः प्रवर्तमानः। गतरात्रौ ईरान देशस्य मशहदतः 300 भारतीयाः नागरिकाः स्वदेशं प्रत्यानीताः। एतावता 17,111 संख्याकाः भारतीयाः सुरक्षितं समानीताः। अमितशाहः अद्य रायपुरनगरे वामपन्थ्युग्रवादे कुर्यात् समीक्षोपवेशनम्। छत्तीसगढ़ राज्यस्य अथ प्रतिवेशि राज्यानां डीजीपी एडीजीपी पदासीनाः अधिकारिणः कुर्युः सुरक्षाविषयिणीं चर्चाम्। नेशनल फोरेंसिक साइंस यूनिवर्सिटी इत्यस्य रायपुर परिसरस्य स्थापयेत् असौ आधारशिलाम्। उत्तरभारते प्रावृषः आगमनसंकेतेन सह औष्ण्यं किञ्चित् न्यूनतां गतम्। ऋतुविभागानुसारम् आगामि दिनद्वयं यावत् दिल्लीम् अथ राष्ट्रिय राजधानी क्षेत्रं प्राप्नुयात् प्रावृट्। तत्रैव पूर्वोत्तरक्षेत्रे अद्य अतिवृष्टेः अस्ति संभावना। अधुना मुख्या काचित् एका वार्ता आप्यमाना अस्ति। तावत् ईरान इस्राएल देशयोः संघर्षे अधुना संयुक्त राज्य अमेरिका देशः साक्षात् प्रविष्टः अस्ति। ईरान देशस्य 3 परमाणुकेन्द्रेषु संयुक्त राज्य अमेरिका देशेन आक्रमणं कृतमस्ति। फोर्डो, नन्ताज़, इस्फहान इत्येतेषु न्यूक्लियर साइट्स इति परमाणुकेन्द्रेषु संयुक्त राज्य अमेरिका देशेन कृतम् आक्रमणं संयुक्त राज्य अमेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ जनसञ्चारमाध्यमेन इमां सूचनां प्रकाशितवान्। संयुक्त राज्य अमेरिका आक्रमणम् एतत् सफलं संसूचितवान् अस्ति। डोनाल्ड ट्रम्प इत्यसौ उक्तवान् यत् अधुना शान्तिसमयः अस्ति। ईरान इस्राएल देशयोः संघर्षे अधुना संयुक्त राज्य अमेरिका देशस्य साक्षात् प्रवेशः जातः। संयुक्त राज्य अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः जनसञ्चारपटले ट्रूथ इत्यत्र लिखितवान् यत् संयुक्त राज्य अमेरिकीय वायुसेनया ईरान देशस्य न्यूक्लियर साइट्स फोर्डो, नन्ताज़, एस्फहान इत्येतेषु स्थलेषु आक्रमणं कृतम्। संयुक्त राज्य अमेरिकीयः राष्ट्रपतिः एतत् आक्रमणं सफलम् उक्तवान्। अथ सर्वेभ्यः संयुक्त राज्य अमेरिकीय सैनिकेभ्यः वर्धापनानि अपि प्रदत्तवान्। एकादशे अन्ताराष्ट्रीय योग दिवसावसरे प्रधानमन्त्री नरेन्द्र मोदी ह्यः विशाखापत्तनम् इत्यत्र राष्ट्रीय समारोहस्य नेतृत्वं कृतवान्। विशाखापत्तनम् इत्यत्र स्थिते समुद्रतटे कॉमन योग प्रोटोकॉल इत्येतस्मिन् योगाभ्याससत्रे 3 लक्षाधिकाः प्रतिभागिनः सहभागितां कृतवन्तः। योग संगम कार्यक्रमः समग्रे भारते 3.5 लक्षाधिकस्थानेषु योगपत् आयोजितं गतः। ऐषमः योगदिवसस्य विषयः वर्तते पृथिव्यै समानस्वास्थ्याय च योगपद्योगः। प्रधानमन्त्री नरेन्द्र मोदी एतस्मिन् अवसरे उक्तवान् यत् विविधेषु क्षेत्रेषु अशान्तिः अस्थिरता च वर्धमाना अस्ति। एतादृश्याम् अवस्थायां योगेन वयं शान्तिं तत्सम्बद्धां दिक् च प्राप्तुं शक्नुमः। असौ वैश्विकसमुदायं प्रति आग्रहं कृतवान् यत् महत्त्वपूर्णे अवसरे मानवतायै योगस्य समारम्भकत्वेन अन्ताराष्ट्रीय योग दिवसः आचरितः स्यात् इति। दुर्भाग्य से आज पूरी दुनिया किसी न किसी तनाव से गुजर रही है। कितने ही क्षेत्रों में अशांति और अस्थिरता बढ़ रही है। ऐसे में योग से हमें शांति की दिशा मिलती है। योगा इज द पॉज बटन दैट ह्यूमैनिटी नीड्स टू ब्रीथ, टू बैलेंस, टू बिकम होल अगेन। मैं विश्व समुदाय से
आज के इस महत्वपूर्ण अवसर पर एक आग्रह करूंगा। लेट दिस योगा डे मार्क द बिगिनिंग ऑफ योगा फॉर ह्यूमैनिटी 2.0, where inner peace becomes global policy, जहां योग सिर्फ पर्सनल प्रैक्टिस न रहे बल्कि ग्लोबल पार्टनरशिप का माध्यम बने, जहां हर देश, हर समाज योग को जीवन शैली और लोक नीति का हिस्सा बनाए, जहां हम मिलकर एक शांत, संतुलित और सस्टेनेबल विश्व को गति दें, जहां योग विश्व को टकराव से सहयोग और तनाव से समाधान की ओर ले जाए। अंतर्राष्ट्रीय योग दिवसस्य अवसरे प्रधानमंत्री मोदी एकां प्रैषचिटिकामपि तत्र लोकार्पितवान्। विशाखापट्टनम इत्यत्र आयोजितं गतस्य अन्ताराष्ट्रीय योग दिवसपरस्य मुख्य कार्यक्रमस्य सञ्चालनं मोरारजी देसाई राष्ट्रीय योग संस्थानस्य निदेशकः काशीनाथ समगंजी इत्यसौ कुर्वन् आसीत्। सञ्चालनक्रमे असौ विज्ञापितवान् यत् योगाभ्यासेन शरीरे मनसि च अत्युत्तमाः प्रभावाः भवन्ति इति। कॉमन योगा प्रोटोकॉल जो है 45 मिनट का, वो जब हम करते हैं शरीर और मन के ऊपर उसका प्रभाव गिरता है और आप एक बार 45 मिनट जैसे ही करेंगे ना उसका प्रभाव दिखना शुरू हो जाता है। और उससे ज़्यादा जब प्रधानमंत्री जी हमारे सामने रहेंगे उनके तेजस के सामने और अच्छा ऊर्जा बढ़ जाता है। और ये भी अच्छा रहा कि जब कार्यक्रम होने के बाद प्रधानमंत्री जी जा रहे थे, हम वहाँ थे, फिर प्रधानमंत्री हमसे मौखिक रूप से पूछे भाई आप कहाँ से हैं। हमें भी इतना गर्व महसूस हुआ कि हम भी भारत सरकार आयुष मंत्रालय के मोरारजी देसाई राष्ट्रीय योग संस्थान के बहुत अच्छा लगा। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या अन्ताराष्ट्रीय योग दिवसे देहरादून प्रवासक्रमे तत्र एव सहस्राधिकसंख्याकैः जनैः समं योगासनानि कृतवती। तत्र राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या उक्तवती यत् योगः सकलमानवतायाः रिक्थत्वेन परिगण्यते इति। अन्ताराष्ट्रीय योग दिवसावसरे नवदिल्ल्याः लालकिला इत्याख्ये प्राङ्गणे ब्रह्मकुमारी संघटनेन सामूहिक योगः समायोजितः। एतस्मिन् कार्यक्रमे भूयोपि 20,000 जनाः सम्मिलिताः अभवन्। अत्रावधौ विश्वशान्तेः सद्भावस्य च प्रार्थनया सह सामूहिक योगाभ्यासः समभवत्। ध्येयं यत् अस्य कार्यक्रमस्य आयोजनम् आयुष मन्त्रालय मोरारजी देसाई राष्ट्रीय योग संस्थानयोः संयुक्त तत्त्वावधाने सञ्जातम्। लोकसभाध्यक्षः ओम बिरला इत्येषः अपि एतस्मिन् कार्यक्रमे सम्मिलितः अभवत्। असौ उक्तवान् यत् योगः अस्माकं प्राचीनतमा पद्धतिः अस्ति, अथ योगः जीवनस्य समग्र विकासं कृत्वा अस्माकं कार्यकुशलतां संवर्धयति इति। अन्ताराष्ट्रीय योग दिवसस्य उपलक्ष्ये राजस्थानस्य उदयपुरे योगकार्यक्रमः आयोजितः गतः। कार्यक्रमे एतस्मिन् बोहरा समुदायस्य जनाः अपि योगाभ्यासं कृतवन्तः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः आह्वाने बोहरा समुदायस्य जनाः योगासनानि कृत्वा शान्तेः एकतायाश्च सन्देशं प्रदत्तवन्तः। बोहरा समुदायस्य अब्दुल हुसैनः कथितवान् यत् प्रधानमन्त्रिणः मोदिनः सर्वेषां धर्माणां संयोजनस्य पदक्षेपः योगस्य माध्यमेन सार्थकः भवति इति। केंद्रीय गृह सहकारिता मंत्री अमित शाह मुंबई महानगरे अन्ताराष्ट्रीय सहकारिता वर्षस्य उपलक्ष्ये राष्ट्रीय संगोष्ठीं समबोधयत्। गृहमंत्री अमित शाह सहकारिता क्रान्तेः महत्त्वम् अथ प्रशासनेन उत्थापितान् महत्त्वपूर्णगतान् उपक्रमान् प्रकाशयन् उक्तवान् यत् समग्र विश्वस्मै सहकारिता एका आर्थिकी व्यवस्था अस्ति, परञ्च भारतार्थं पारम्परिकं जीवनदर्शनम् अस्ति इति। ईरान देशतः स्वनागरिकानां प्रत्यानयनार्थं भारतम् ऑपरेशन सिंधु इत्येतत् अभियानम् उद्घाटितवत्। अत्र क्रमे विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवालः सामाजिकान्तर्जालपटले एक्स इत्यत्र एतस्मिन् विषये सूचनां प्रदत्तवान्। असौ लिखितवान् यत् ईरान देशस्य
मशहदनगरात् 90,200 भारतीयनागरिकाः विशेषविमानसेवया सुरक्षितरूपेण भारतं प्रत्यानीताः सन्ति इति। दिल्ल्यां विविधेषु भागेषु गतसायं वृष्टिः अभवत्, येन वातावरणे किञ्चित् शीतलत्वम् आगतम्। वृष्टिकारणेन तापमानम् अपेक्षया न्यूनतां गतम्। महदौष्ण्येन त्रस्ताः दिल्लीवासिनः तावत् क्षणिकशान्तिम् अन्वभवन्। ऋतुविभागेन आगामिषु कतिपयदिनेषु अल्पवृष्टेः अथ तीव्रवातस्य सम्भावना प्रकटिता अस्ति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।